करिष्वस्यै दत्त्वायाथास्तन्नवसु प्रत्येषा पद्मती भूत्याहवच्चासा दीर्घायुरस्य एषन्ते अस्यात् ज्ञातयः पतिर्बन्धे इह प्रियं प्रजया ते समृद्ध्यता धनो नामनिष्टिमुदयेन सुपुत्रा सुभगा साती पूजार्पेशो नायतु हस्ता प्रसरस्वते प्रभाद्यो भगत्याय हस्तं मया पत्या जनदष्टि विश्वमाधुर्यश्नुतं क्रीडन्तौ पुत्रैर्नप्यथानो तस्या सस्काय भेषजम् तस्यागामेन कृतो अभ्यानदर्कं सनरगात्सेदुः तासो अध्वरां हयत्प्रजापते सवेदपुत्रः ममुष्मो विदेदिवे वाममस्मभ्यगूतान्दमन्यस्त्रबलप्रभर्माधुरे प्रयत्नवक्षेदिति विष्णो अस्मि समस्त दुरितक्षय द्वारा श्री परमेश देवता सार्वभौम श्री तस्मारंगमामभोय शिक्षया शुद्धात्मने समर्पयामि अभिवस्त्र ओम सुमुखाय नमः ओम इमं मे वरुणस्वधीहव मध्यातमणया समर्पयामि कुंभे सकल देवताधिपतिं वरुणं ध्यायामि समर्पयामि उभयदार्थं पुष्पाञ्जलेव सकितः पवित्रेण सवेन च अस्तुतः लोकप्रकाशकाय नमः लोकदाक्षिणे नमः त्रिविधदाक्षिणे नमः दर्पणेषु सूर्याय नमः इंद्राय नमः तमिलयोगाय नमः तिले अनलाय ईशानमूर्ताय नमः धूममुनि सत्पुरुषमूर्ताय नमः पूर्वमुनि समस्त देवी देवताभ्यो नमः नानाविधराजनं दर्शयामि नीराजनानन्तरात्मने समर्पयामि सन्निधानदक्षते कमले नानागन्धे अवयक्षणो वर्णगमनानो वीधिमुनिको समवदये धिक्काः भिन्नानन्द स्वाहा ओम भर्गवस्व स्वाहा पूर्णाहुति द्रव्यानि गन्धर्व నిర్మల చండికేశ్వర మీ స్వామి వారి గుణాతిశయములు మాకు వివాహం ఆడుకు గంగా భవాని ఈ ముహూర్తము
అని తెలుసుకున్నటువంటి గర్జలను